नमो नमः मित्राणि। पूर्वं वयं बालतोषिणी पुस्तिकायाः एकदण्ड शून्य एक एवं च एकदण्ड शून्य द्वे पाठमाश्रयोः अध्ययनं कृतवन्तः। अधुना अस्मिन् वीडियो मध्ये एकदण्ड शून्य त्रयस्तः एकदण्ड शून्य अष्ट पर्यन्तम् अभ्यासं करिष्यामः। उदाहरणं पश्यतु, वाक्यं लिखतु। विवेकानंद ग्रंथालयः अस्ति, पुस्तकमस्ति, लेखकस्य नाम अपि अस्ति। उदाहरणमस्ति शाकुन्तलं कालिदासः। उदाहरणं शाकुन्तलस्य लेखकः कालिदासः इति अस्ति। तदनुसारं वयम् अपि वाक्यं लिखिष्यामि। यथा रामायणं वाल्मीकिः। वाक्यं भविष्यति रामायणस्य लेखकः वाल्मीकिः। महाभारतं व्यासः। वाक्यं महाभारतस्य लेखकः व्यासः। मेघदूतं कालिदासः। वाक्यं मेघदूतस्य लेखकः कालिदासः। किरातार्जुनीयं भारविः। वाक्यं भविष्यति किरातार्जुनीयस्य लेखकः भारवी। कस्य वर्णः कः इति लिखतु। आकाशः, काकः, शुकः, कुङ्कुमं, क्षीरं, चन्दनं। कृष्णः, पीतः, नीलः, रक्तः, श्वेतः, हरितः इति शब्दाः सन्ति। उदाहरणमस्ति काकस्य वर्णः कः। उत्तरमस्ति काकस्य वर्णः कृष्णः। तदनुसारं वाक्यं भविष्यति प्रश्नार्थकवाक्यमस्ति। प्रथमम् आकाशस्य वर्णः कः। उत्तरमस्ति आकाशस्य वर्णः नीलः। द्वितीयं शुकस्य वर्णः कः। उत्तरं शुकस्य वर्णः हरितः। कुङ्कुमस्य वर्णः कः। कुङ्कुमस्य वर्णः रक्तः। क्षीरस्य वर्णः कः। क्षीरस्य वर्णः श्वेतः। चन्दनस्य वर्णः कः। चन्दनस्य वर्णः पीतः। उदाहरणं पश्यतु वा अभ्यासं करोतु। यथा उदाहरणः अस्ति बालकः बालकस्य। तदनुसारं रामः रामस्य। युवकः युवकस्य। सहोदरः सहोदरस्य। अध्यापकः अध्यापकस्य। सेवकः सेवकस्य। पाचकः पाचकस्य। गायकः गायकस्य। चोरः चोरस्य। देशः देशस्य। मार्गः मार्गस्य। उदाहरणमस्ति फलं शब्दः फलस्य। भवनं शब्दः अस्ति भवनस्य। मन्दिरं मन्दिरस्य। राज्यं राज्यस्य। गृहं गृहस्य। पत्रं पत्रस्य। कङ्कणं कङ्कणस्य। दूरदर्शनं दूरदर्शनस्य। जलं जलस्य। पुस्तकं पुस्तकस्य। उपनेत्रं उपनेत्रस्य। उदाहरणं पश्यतु, अभ्यासं करोतु। उदाहरणमस्ति सीता सीतायाः। बालिका बालिकायाः। अग्रजा अग्रजायाः। अनुजा अनुजायाः।
छात्रा छात्रायाः अध्यापिका अध्यापिकायाः सेविका सेविकायाः गायिका गायिकायाः माला मालायाः पत्रिका पत्रिकायाः कथा कथायाः। उदाहरणमस्ति लेखनी शब्दः अस्ति लेखन्याः युवती युवत्याः नदी नद्याः घटी घट्याः अंकनी अंकन्याः जननी जनन्याः पत्नी पत्न्याः काशी काश्याः गृहिणी गृहिण्याः वाणी वाण्याः वीथी वीथ्याः। उदाहरणं पश्यतु वाक्यं लिखतु। सुमित्रा पतिः दशरथः। उदाहरणमस्ति सुमित्रायाः पतिः दशरथः। तदनुसारं वयमपि वाक्यं लिखिष्यामि। वाक्यं भविष्यति सीता पतिः रामः। वाक्यं भविष्यति सीतायाः पतिः रामः। राधा पतिः कृष्णः। वाक्यं राधायाः पतिः कृष्णः। सुभद्रा पतिः अर्जुनः। वाक्यं सुभद्रायाः पतिः अर्जुनः। अहल्या पतिः गौतमः। वाक्यं अहल्यायाः पतिः गौतमः। उमा पतिः महेश्वरः। तो उमायाः पतिः महेश्वरः। उदाहरणं पश्यतु वाक्यं लिखतु। उदाहरणमत्र अस्ति दशरथस्य पत्नी सुमित्रा। दशरथस्य पत्नी सुमित्रा। शब्दानि सन्ति दशरथः पत्नी सुमित्रा। तदनुसारं रामः पत्नी सीता। वाक्यं भविष्यति रामस्य पत्नी सीता। कृष्णः पत्नी राधा। वाक्यं भविष्यति कृष्णस्य पत्नी राधा। अर्जुनः पत्नी सुभद्रा। वाक्यं अर्जुनस्य पत्नी सुभद्रा। गौतमः पत्नी अहल्या। वाक्यं गौतमस्य पत्नी अहल्या। महेश्वरः पत्नी उमा। वाक्यं भविष्यति महेश्वरस्य पत्नी उमा। सूचना अस्ति। उदाहरणं पश्यतु वाक्यं लिखतु। अत्र दीर्घ इकारान्त स्त्रीलिङ्ग शब्दाः सन्ति। अत्र पुल्लिङ्ग शब्दाः सन्ति। वाक्यं उदाहरणं देवक्याः पतिः वसुदेवः इति अस्ति। तदनुसारं वाक्यं भविष्यति शब्दाः सन्ति गान्धारी पतिः धृतराष्ट्रः। वाक्यं भविष्यति गान्धार्याः पतिः धृतराष्ट्रः। शब्द कुन्ती पतिः पाण्डुराजः। वाक्यं कुन्त्याः पतिः पाण्डुराजः। दमयन्ती पतिः नलः। वाक्यं दमयन्त्याः पतिः नलः। पार्वती पतिः शिवः। वाक्यं पार्वत्याः पतिः शिवः। कैकेयी पतिः दशरथः। वाक्यं कैकेय्याः पतिः दशरथः। उदाहरणं पश्यतु वाक्यं लिखतु। उदाहरणमस्ति वसुदेवस्य पत्नी देवकी। तदनुसारं शब्दाः सन्ति धृतराष्ट्रः पत्नी गान्धारी।
वाक्यं भविष्यति धृतराष्ट्रस्य पत्नी गान्धारी, पाण्डुराजः पत्नी कुन्ती। वाक्य पाण्डुराजस्य पत्नी कुन्ती, नलः पत्नी दमयन्ती, नलस्य पत्नी दमयन्ती, शिवः पत्नी पार्वती। वाक्यं भविष्यति शिवस्य पत्नी पार्वती, दशरथः पत्नी कैकेयी। वाक्यं भविष्यति दशरथस्य पत्नी कैकेयी। धन्यवादः मित्राणि। यदि अयं पाठः उपयोगी अभवत् तर्हि कृपया चैनलं सब्स्क्राइब करोतु तथा अभिप्रायं कमेंट द्वारा निवेदयतु। पुनरपि शिक्षायाः यात्रायां मिलामः। शुभं भवतु। नमो नमः।